अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्यां वैश्विक वायु परिवहन संघस्य 81तमं वार्षिक सम्मेलनम् अद्य सम्बोधयेत्। सम्मेलने विमाननोद्योग सम्बद्धेषु प्रमुखेषु विषयेषु भवेत् विचार विशेषः। प्रवर्तमानः अस्ति ऑपरेशन सिन्दूर इत्येतस्य विशेषाभियानस्य आतङ्कवादविरुद्धम् आविश्वम् औचित्यविचारप्रसारः। अल्जीरिया, स्पेन, ब्रिटेन, लाइबेरिया, ब्राजील देशान् समेत्य अनेकेषु देशेषु सर्वदलीयानि प्रतिनिधिमण्डलानि भारतीयानि प्राप्नुवन्ति व्यापकं समर्थनम्। पैराग्वे इत्येतस्य देशस्य राष्ट्रपतिः सैंटियागो पेना इत्यसौ अद्य आरभ्य स्यात् भारतयात्रायां। राष्ट्रपतिना उपराष्ट्रपतिना अथ प्रधानमन्त्रिणा समं कुर्यादसौ मेलनम्। अन्यैः गणमान्यैः सह अपि अस्ति तदीयः मेलनकार्यक्रमः। पूर्वोत्तरदिग्वर्तिभागे अतिवृष्ट्या जलौघेन च स्थितिः अस्ति जायमाना गंभीरा। गृहमन्त्री असम, सिक्किम, अरुणाचल प्रदेश, मणिपुर राज्यानां समीक्षितवान् स्थितिम्। दुष्प्रभावितस्थलेषु राष्ट्रियापत् राज्यापत् प्रतीकारबलसमूहस्य भारतीयसेनायाः च सततं दृश्यमाना अस्ति उपस्थितिः। अथ क्रीडावार्तासु मुम्बै इण्डियन्स् इत्येतद्दलविरुद्धं पंजाब किंग्स् इत्येतेन दलेन 5 ओभरक्षा पुरस्सरम् अवाप्तः विजयः। निर्णायकस्पर्धायां रॉयल चैलेंजर्स बेंगलुरु इत्येतद्दलविरुद्धं पंजाब किंग्स् इत्येतद्दलं साम्प्रतं सन्नद्धम्। दलद्वयमेव IPL इत्येतस्याः विजेतृवैजयन्तीं प्रथमतः स्वायत्तीकर्तुं प्रयतेत। साम्प्रतं वार्ताः विस्तृतीकृताः। वैश्विक विमानन क्षेत्रे भारतस्य वर्धमानां शक्तिं वर्णयत् नवदिल्ल्याम् 81तमं वैश्विक वायु परिवहन संघ सम्मेलनं समारब्धमस्ति। जून मासस्य प्रथमदिनाङ्कतः तृतीयं दिनाङ्कं यावत् आयोज्यमानस्य एतस्य सम्मेलनस्य आयोजने तावत् इण्डिगो इत्येतस्य समवायस्य महत्त्वपूर्णा भूमिका अस्ति। एतत् सम्मेलनं 83-19तमाब्दात् अनन्तरं प्रथमं तावत् भारते आयोज्यमानमस्ति। अत्र सम्मेलने भूयोपि 17 वैश्विकप्रतिनिधयः, कार्यकारी प्रमुखाः, नीतिनिर्मातारः च सम्मिलिताः सन्ति। सम्मेलने प्रधानमन्त्री नरेन्द्र मोदी मुख्यवक्तृत्वेन अद्य उपस्थितः स्यात् इति अवधेयास्पदम्। पैराग्वे इत्येतस्य देशस्य राष्ट्रपतिः सैंटियागो पेना इत्यसौ अद्य आरभ्य भारतयात्रायां स्यात्। राष्ट्रपतिना उपराष्ट्रपतिना अथ प्रधानमन्त्रिणा समम् असौ मेलनमपि कुर्यात् अथ असौ अन्यैः गणमान्यैः सह अपि सम्मिलेत्। ऑपरेशन सिन्दूर इत्येतस्य विशेषाभियानस्य आतङ्कवादविरुद्धम् आविश्वम् औचित्यविचारप्रसारः भारतपक्षतः प्रवर्तमानः अस्ति। अत्र क्रमे अल्जीरिया, स्पेन, ब्रिटेन, लाइबेरिया, ब्राजील देशान् समेत्य अनेकेषु देशेषु गतानि सर्वदलीयानि भारतीयानि प्रतिनिधिमण्डलानि तत्तद्देशानां व्यापकं समर्थनमपि प्राप्नुवन्ति इति अवधेयास्पदम्। केन्द्रीय गृहमन्त्री अमित शाहः गतदिने पश्चिमबङ्गालस्थे नेताजी इण्डोर स्टेडियम् इत्यत्र विजयसङ्कल्पकार्यकर्तृसम्मेलनं सम्बोधितवान्। तत्र अमित शाहः रवीन्द्रनाथ टैगोर, स्वामी विवेकानन्द, रामकृष्ण परमहंस, नेताजी सुभाषचन्द्र बोस सदृशान् पश्चिमबङ्गालस्य महापुरुषान् स्मरन् स्वीयम् उद्बोधनं समारब्धवान्। ततः ममता बनर्जी प्रशासनम् आक्षेपन्नसौ उक्तवान् यत् महनीया हि भूमिः एषा साम्प्रतिक राज्यप्रशासनेन भ्रष्टाचारावैध प्रवेश, स्त्रीविरुद्धात्याचारादि कृत्यानां केन्द्रत्वेन निर्मिता इति। जिस भूमि ने सालों तक पूरे भारत का मार्गदर्शन करने का काम किया, चाहे ज्ञान हो, विज्ञान हो, धर्म हो, स्वतंत्रता संग्राम हो, हर क्षेत्र में सालों तक
बंगाल ने भारत का नेतृत्व करा और वही बंगाल में कई सालों तक कम्युनिस्टों का शासन रहा और उसके बाद मां माटी मानुष का नारा देकर ममता दीदी आई और उन्होंने ये महान बंग भूमि को आज घुसपैठ, भ्रष्टाचार, स्त्रियों पर अत्याचार, अपराध, बम धमाके और हिंदुओं के साथ दुराचार का केंद्र बनाकर रख दिया है। दुराचार का केंद्र बना। पश्चिम बंगाल राज्ये निर्वाचन परां हिंसाम् अथ भाजपा इत्येतस्य दलस्य सहस्रशः कार्यकर्तॄणां हत्यां च अभिलक्ष्य अमित शाहः ममता बनर्जी नेतृत्वयुतं प्रशासनं विनिन्दितवान्। आगामि वर्षात्मके निर्वाचने भाजपा इत्येतस्य दलस्य जयः भविष्यति इति तावत् तेन सविश्वासं जनता समाश्वासिता। एतेषु दिवसेषु पूर्वोत्तरवर्तिराज्येषु अतिमात्रं वृष्टिः जायमाना। मिजोरम, असम, मणिपुर, त्रिपुरा, अरुणाचल प्रदेश, सिक्किम इत्येतेषु राज्येषु जायमानेन भूस्खलनेन च स्थितिः इतोपि गंभीरा अस्ति। जनाः गृहं परित्यज्य साहाय्यशिबिरेषु गन्तुं विवशाः सन्ति। तत्रत्यां गंभीरां स्थितिं सन्धार्य केन्द्रीय गृहमन्त्री अमित शाह असम, अरुणाचल प्रदेश, सिक्किम राज्यानां मुख्यमन्त्रिभिः मणिपुरस्य च राज्यपालेन समं संवादं कृतवान्। सर्वसम्भवसहायतां च समाश्वासितवान्। अवधेयास्पदं यत् एतेषु दिवसेषु पूर्वोत्तरदिग्वर्ति भारतस्य अनेकानि स्थलानि जलौघस्थितिं सम्मुखीकुर्वन्ति। तत्र राज्येषु अनेकानि गृहाणि नष्टानि, मार्गीयः सम्पर्कः च दुष्प्रभावितः अपि जातः, येन सहस्रशः जनाः दुष्प्रभाविताः दरीदृश्यन्ते। पंडित दीनदयालोपाध्यायस्य एकात्ममानववाद विषयम् अवलम्ब्य प्रकाशितानां भाषणानां 60तमवर्षपूर्त्यवसरे द्विदिवसीया संगोष्ठी समायोजिता जाता। नवदिल्लीस्थिते NDMC कन्वेन्शन सेंटर इत्यत्र आयोजितायां संगोष्ठ्यां प्रदर्शन्याः अपि आयोजनमभवत्। अत्रावसरे केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः पंडित दीनदयालोपाध्यायस्य एकात्ममानववादयोः सिद्धान्ताः साम्प्रतमपि जगतः कृते प्रासङ्गिकाः इति प्रतिपादितवान्। अयोध्यायां नवनिर्मितं दिव्यं भव्यं च राममन्दिरम् एकस्य परस्यापि प्राणप्रतिष्ठापरस्य कार्यक्रमस्य साक्षित्वं भजेत। सनातनधर्मावलम्बिभ्यः तावत् कार्यक्रमः एषः धार्मिकः, आध्यात्मिकः च सन्देशभूतः सिद्ध्येत्। प्राणप्रतिष्ठापरस्य एतस्य कार्यक्रमस्य सम्पूर्णकर्मकाण्डव्यवस्थाम् आचार्य जयप्रकाशः एकाधिकैकशतसङ्ख्याकैः वैदिकसहयोगिभिः सह सम्पादयिष्यति। राममन्दिरस्य प्रथमतले स्थापितायाः रामसभायाः प्रतिष्ठापनपरः कार्यक्रमः अद्य प्रभृति जून मासस्य 5 दिनाङ्कं यावत् प्रचलिष्यति। श्रीरामजन्मभूमितीर्थक्षेत्रन्यासस्य महासचिवः चम्पतरायः एतस्मिन् विषये सूचितवान् यत् प्राणप्रतिष्ठापरः मुख्यः कार्यक्रमः तु जून मासस्य 5 दिने 11 वादने अभिजित् मुहूर्ते प्रारब्धः स्यात्। तावत् तदा मुख्यमन्त्री योगी आदित्यनाथः कार्यक्रमस्य मुख्यातिथित्वम् अपि भजेत। सूचना प्रसारण मंत्रालयस्य सचिवः संजय जाजू इत्यसौ अचिरादेव भारतीय जनसञ्चार संस्थानस्य ढेङ्कनाल परिसरस्य निरीक्षणपरं भ्रमणं कृतवान्। स्वभ्रमणावधौ असौ संस्थाने अनुष्ठीयमानानां विभिन्न विकासात्मक कार्याचरणानाम् अपि समीक्षां विहितवान्। संजय जाजू इत्येतस्मै परिसरस्य एतस्य क्षेत्रीय निदेशकः प्रोफेसर डॉक्टर आनंद प्रधानः शैक्षणिकाधारभूतावसंरचनायाः संवर्धनविषये, उच्चगुणवत्तायुतानां शिक्षाप्रणालीनां कार्यान्वयनविषये, नवीनपाठ्यक्रमसम्बद्धानाम् उपक्रमाणां सन्दर्भे च सूचनां प्रदत्तवान्। अत्रावधौ सूचना प्रसारण मंत्रालयस्य सचिवः अभिव्यक्तवान् यत् IIMC इत्येतस्य परिसरस्य सततं विकासं सुनिश्चेतुं संस्थानस्य च शैक्षणिकोत्कृष्टतां स्थापयितुं नियमितरूपेण एवमेव समीक्षा विधास्यते इति। मंगोलिया देशस्य उलानबटार स्थिते विशेष बल प्रशिक्षण केन्द्रे भारत मंगोलिया देशयोः मिथः संयुक्त सैन्याभ्यासस्य
नोमैडिक एलिफेंट इत्याख्यस्य 17 संस्करणम् आयोज्यमानमस्ति। ध्यातव्यमस्ति यत् परह्यः समारब्धः सैन्याभ्यासः एषः मासस्य एतस्य 13 दिनाङ्कं यावत् प्रचलिष्यति। तावत् औद्घाटनिके समारोहे मंगोलियादेशे भारतस्य राजदूतम् अतुल मल्हारी गोत्सुवे इत्येतं मंगोलियादेशस्य सेनायाः मेजर जनरल लखगवासुरेन गनसेलम इत्येतं च समेत्य अनेके प्रमुखाः गणमान्याः भागं विहितवन्तः। संयुक्तसैन्याभ्यासः एषः वस्तुतः उभयोः देशयोः सशस्त्रबलानां मध्ये अधिकं सहयोगम् अथ पारस्परिकसमन्वयं च संवर्धयिष्यति। एतेन हि संयुक्ताभ्यासेन न केवलम् उभयोः देशयोः सेनानां परिचालनतत्परता सुदृढा भविष्यति, प्रत्युत द्विपक्षस्तरीय रक्षासम्बन्धाः इतोपि प्रबलाः भविष्यन्ति इति समाकल्यते। केन्द्रीय स्वास्थ्य मंत्रालयः कोविड-19 इत्येतस्य संक्रामकरोगस्य पुनरपि जायमाने प्रसारविषये विशेषावधानयुतः। केन्द्रीय स्वास्थ्य मंत्रालयः अन्येषां विभिन्नानां स्वास्थ्याभिकरणानां माध्यमेन निरन्तरम् एतत्सम्बद्धां स्थितिं निरीक्षते। अनेकेषु राज्येषु कोविड इत्येतस्य अनेकानि प्रकरणानि साधारणप्रकृतिकानि एव सन्ति, अतः एतस्मिन् विषये अधिकभीतेः आवश्यकता नास्ति। यद्यपि एषु दिवसेषु ज्ञातेषु 30,000-अधिकेषु कोविड इत्येतत् संक्रामकरोगाधृतप्रकरणेषु अधिकानि केरल, महाराष्ट्र, दिल्ली, कर्नाटक राज्येभ्यः सूच्यमानानि सन्ति। तथापि स्वास्थ्य विशेषज्ञाः तावत् लभ्यमानानां सन्दर्शानाम् आधारेण कोशिकीयम् अनुक्रमणं परीक्षमाणाः। राज्यप्रशासनानि अपि कोविड इत्येतस्य रोगस्य नूतनानां प्रकरणानां विषये जागरूकाणि भूत्वा जनान् यथावश्यकम् उपायम् आचरितुं प्रेरयन्ति। पूर्वतः अन्यरोगादिभिः आक्रान्ताः उच्चक्षत्यर्थं च शङ्किताः जनसमूहाः परं स्वास्थ्यसुरक्षाविषये अधिकावधानम् आचरन्तु इति चिकित्सकाः विशेषपरामर्शं प्रयच्छन्ति। सर्वे फेनकादिभिः सहस्तप्रक्षालनं, स्वच्छतायाः परिपालनं कुर्वन्तु इति विशेषाग्रहः अपि तैः चिकित्सकैः एव विधीयमानः। ICMR इत्येतस्य अर्थात् भारतीय चिकित्सानुसन्धान परिषदः महानिदेशकः डॉक्टर राजीव बहल इत्यसौ उक्तवान् यत् भारते कोविड-19 इत्येषः संक्रामकरोगः यद्यपि प्रवर्धमानः, परं साम्प्रतमेतस्य रोगस्य एष प्रकारः तथा चिन्ताकरः, घातकः वा नास्ति इति। भारतीय ऋतुविज्ञान विभागस्य अनुसारं जून मासात् सेप्टेम्बर मासं यावत् देशस्य अधिकेषु भागेषु सम्यक् वृष्टेः अनुमानमस्ति। पृथ्वी विज्ञान मन्त्रालयस्य सचिवः डॉक्टर M रविचन्द्रन् इत्यसौ अचिरादेव वार्ताहरान् सम्बोधयन् प्रतिपादितवान् यत् ऐषमः सामान्यतः अधिकवृष्टेः सम्भावना अस्ति इति। विशेषतः भारतस्य मध्यवर्तिषु, दक्षिणवर्तिषु च क्षेत्रेषु सामान्यतः अधिकवृष्टिः अनुमीयमाना अस्ति। पूर्वोत्तरवर्ति भागे अतिवृष्ट्या जलौघेन च स्थितिः गंभीरा जायमाना अस्ति। तावत् गृहमन्त्री असम, सिक्किम, अरुणाचल प्रदेश, मणिपुर राज्यानां प्रमुखैः समं संवादं समाचर्य तत्रत्यां स्थितिं समीक्षितवान्। दुष्प्रभावितस्थलेषु सहायताकार्यार्थं राष्ट्रियापत्, राज्यापत् प्रतिकारबलसमूहस्य, भारतीयसेनायाः च बलानि नियोजितानि सन्ति। नाइजीरिया देशस्य मध्यवर्ति क्षेत्रे आगतेन तीव्रगतिकेन जलविप्लवेन उपद्विशतं जनाः मृत्युमुपगताः। नाइजर नद्याः तटवर्ति मोक्वा नगरे अथ समीपवर्ति क्षेत्रेषु च वेगयुतात् जलविप्लवात् अनेकानि भवनानि, गृहाणि वा ध्वस्तानि, जलमग्नानि च जातानि। तत्रत्य जनसञ्चारमाध्यमानुसारेण 30,000-अधिकाः परिवाराः साम्प्रतं गृहरहिताः सन्ति। समग्रतः तत्र साधारणं जनजीवनं जलविप्लववशात् सर्वथा दुष्प्रभावितमस्ति। ऐषमः UEFA चैम्पियंस लीग इत्येतस्याः पदकन्दुकक्रीडा प्रतियोगितायाः अन्तिमः निर्णायकः च सङ्घट्टः पेरिस् सेण्ट् जर्मन् इंटर मिलान् इत्येतयोः दलयोः मिथः जर्मनीस्थ म्यूनिख् नगरस्य एलियाञ्ज् एरिना इत्याख्ये क्रीडाङ्गणे जातः, यत्र पेरिस् सेण्ट् जर्मन् इत्येतेन दलेन इंटर मिलान् इत्येतद्दलविरुद्धं 5-0 इति गोलाङ्कान्तरालेन विजयमवाप्य प्रतियोगिता विजेत्री वैजयन्ती अधिगता। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।